दशमस्कन्धः अथ चतुश्चत्वारिंशोऽध्यायः 44th chapter रागम् अठाना। श्रीशुकोवाच एवं चर्चितसङ्कल्पो भगवान् मधुसूदनः आससादात चाणूरं मुष्टिकं रोहिणीसुतः हस्ताभ्यास्तयोर्बद्ध्वा पद्भ्यामेव च पादयोः विचकर्षतुः अन्योन्यं प्रसख्य विचिकीर्षया रत्निभ्यां जानुभ्यां चैव जानुनी शिरशिष्टोरसोरस्तु अन्योन्यम् अभिजग्दतुः परिभ्रामण विक्षेप परिरम्भावपातनैः उत्सर्पणापसर्पणैश्च अन्योन्यं प्रत्यरुन्दताम् उत्तापनैः उन्नयनैः चालनैः स्थापनैरपि परस्परं जिगीषन्तौ अपचक्रतुरात्मनः तद्बला बलवद्युक्तं समेता सर्वयोषितः पूजः परस्परं राजन् सानुकम्पावरूतजः महानयं बदा धर्म येषां राजसभासदाः हे बला बलवद्युद्धं राज्ञोन्निच्छन्ति पश्यतः वज्रसारसर्वाङ्गौ मल्लौ शैलेन्द्रसन्निभौ क्वच अतिसुकुमाराङ्गौ किशोरो नाप्तयौवनौ धर्मव्यतिक्रमो ह्यस्य समाजस्य ध्रुवं भवेत् यत्र अधर्मः समुत्तिष्ठेत् न स्तेयं तत्र कर्हिचित् न सभां प्रविशेत् प्राज्ञः संयदोषानुस्मरन् अब्रुवन् विब्रुवन्नज्ञो नरकै विषमष्टुते वल्गतः शत्रुमपितः कृष्णस्य वदनाम्बुजम् ईक्ष्यतां श्रमवार्युक्तं पक्वकोशमिवाम्बुभिः किं न पश्यत रामस्य मुखम् आताम्रलोचनम् पुष्टिकं प्रति सामर्शम् आससंरम्भशोभितम् पुण्यामदव्रजभुवो यदयं नृलिङ्गगूढः पुराणपुरुषः वनचित्रमाल्यः गापालयन् सहबल वनयंश्च वेणुं निक्रीडयाञ्चति गिरित्ररमार्चितं गृहे गोप्यः तव किमचरण्यतमुष्यरूपम् लावण्यसारम् असमोर्ध्वम् अनन्यसिद्धम् ऋग्भिः पिबन्त्यनुसवाभिनवम् दुरापम् एकादधाम यशसः श्रिय ऐश्वरस्य यादोहने अवहनने मतनोपलेप प्रेङ्केकनार्बरुदितोक्षणमार्जनादौ गायन्ति चैनमनुरक्तधियो अश्रुकण्ठ्यः धन्याव्रजस्त्रियौरुक्रमचित्तयानाः व्रजाद्व्रजत आविशतश्च सायम् गोभिः समं क्वणयतोऽस्य निशम्यवेणुम् निर्गम्यतूर्णमबलापति भूरि पुण्याः पश्यन्ति सस्मितमुखं सदयावलोकम् एवं प्रभाषमानासु स्त्रीषु योगेश्वरो हरिः शत्रुं मन्तुं मनश्चक्रे भगवान् भरदर्शभ सवया क्रीगिरिः श्रुत्वा पुत्रस्नेहुश्चातुरौ पितरौ अन्वतप्येता पुत्रयोः अबुधौ बलम् तैस्तैर्नियुद्ध विविधिभिः विविधैरच्युतेतरौ युयुधाते तान्योन्यं तदैव बलपुष्टिकौ भगवद्घातनिष्पातैः वज्रनिष्पेषनिष्ठुरैः चाणूरः भज्यमानाङ्गः मवापः तस्येन वेग उत्पत्य वृष्टीकृत्य कराम्बो भगवन्तं वासुदेवं क्रुद्धो वक्षस्य पादद नातिलत्तत्प्रकारेण मालाहतैवद्विपः बाह्वो निकृत्य चाणूरं बहुशो भ्रामयन्नरिः भूपृष्ठे प्रोतयामास तरसा क्षीणजीवितम् निःस्रस्ता कल्पके शस्त्रग इन्द्रध्वजैवापतत् तदैव मुष्टिकः पूर्वं मुष्ट्या विगतेन वै बलभद्रेण बलिना तलेनाभिगतो वृषम् प्रवेपितस्तसरुधिरम् उद्वमन् मुखतोर्दितः यशः पपातो विपस्ते वादाहतैवाङ्घ्रिपः तदक्कूटमनुप्राप्तं रामः प्रहरताम्बरः अवधीलीलया राजन् सावक्यं वां मुष्टिना तर्केव हि शलकृष्टपदा तदक्कूटमनुप्राप्तं रामः प्रहरताम्बरः अवधीलीलया राजन् सावक्यं वां मुष्टिना तर्हे विहिशलकृष्टपदा पहतचीर्षकः विधाविदीर्णस्तोषलकः उभावपि निपेतदुः चारुमुनिमुक्तिके कूडे शले तोषलके हते शेषा प्रदुत्रुर्मल्लाः सर्वे प्राणपरीत्सवः गोपान्वयस्यानाकृष्य तैः संवृज्य जक्रतुः वाद्यमानेषु तूर्येषु वल्गन्तौ रुतनुपुरौ जनाः प्रजगुषुः सर्वे कर्मणा रामकृष्णयोः हृदेकं प्रमुख्याः साधवः साधु साधु इति अदेषु मल्लवर्गेषु विद्रुतेश्च बोधराट् यवारयत् तूर्यानि वाक्यं चेदम् उवाचः निस्सारं
प्रदत्तो वसुदेवात्मजौ पुरात् धनं मरत गोपानानन्दं बद्धीत दुर्मतिं वसुदेवस्तुर्मेधा हन्यदामाश्मसत्तमः उग्रसेन पिता चापि सानुगः परपक्षकः एवं विकर्तमाने वै कंसे प्रकुपितो व्ययः लगिन्नो प्रत्यदरसा मञ्जमुत्तुङ्गमारुहत् तम्माविशन्तमालोक्य मृत्युमात्मन आसनात् परस्मी सगजा उत्थाय चित्रकेशोऽसि चर्मणि तं कट्कपाणिं चरन्दमाशुक्षेणं यथा दक्षिणसव्यमम्बरे समग्रहीतुर्विषहोग्रतेजाय तोरगम् ताक्ष्यसुतः प्रसख्य प्रकृत्य केशेषु चलत्किरीटं निपात्य रङ्गोपरि तुङ्गमञ्जात् तस्योपरिष्टात् स्वयम् अब्जनाभः विश्वाश्रय आत्मतन्त्रः तं सम्परेद विचकर्ष भूमौ हरिण्यते जगतो विपश्यतः आहा इति शब्दः सुमहान् तथा भूत् उदीरितः सर्वजनैर्नरेन्द्र तनित्य उद्विग्नधिया तमीश्वरं विपन्वदन्वा विचरन् स्वपन् श्वसन् तदर्श चक्रायुधमग्रतो यः तदेव रूपं दुरवापमाप तस्यानुजाभ्यन्तरोष्टौ कट्कन्निग्रोधय कादयः अभ्यदावत् अभिक्रुद्धा भ्रातुर्निवेशकारिणः तथापि लभसान्तान्तु संयत्तान् रोहिणी सुतः अहन् परिगमुद्यम्य पशूनिव मृगाधिपः नेतुर्दुन्दुभयोग्यो ब्रह्मेशाध्यायभूतयः पुष्पैकिरन्तः तं प्रीताः शंसुगुणऋतुस्त्रियः तेषां स्त्रियो महाराज सुहृन्मरणदुःखिताः तत्रापि युर्विनिघ्नन्त्यः शीशानस्तु विलोचनाः शयानां वीरशय्यायां पतिरालिङ्ग्य शोचति विलेपुस्वरं नार्यः जन्त्यो मुहुश्रुतः हा नाथा प्रियधर्मज्ञा करुणानाथवत्सला त्वया हतेन निहता वयं ते सकृह प्रजागा त्वया विरहिता पत्या पुरीयं वृषर्षभ न शोभते वयमिव निवृत्तोत्सवमङ्गला अनागसान्तुं भूतानां कृतवान् रोगमङ्गणम् तेने मां भो दशामीतो भूतदृक्को लभेत शम् सर्वेषामिह भूतानामेष हि प्रभवाप्ययः गोप्ता च तद् अवध्यायेन क्वचित् सुखमेदते श्रीशुकोवाच प्रावियोषिताश्वास्य भगवान् लोकभावनः यामाहूलौकिकीं सत्संस्थामदानां समकारयत् मातरं पितरं चैव मोचयित्वा दबन्धनात् कृष्णनामो भवन्दा ते शिरसा स्पृश्य पादयोः देवकी वसुदेवश्च विद्यादिगीश्वरौ रथसम्बन्धनौ पुत्रौ सस्पजातेन शङ्कितौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कंसवधो नाम चतुश्चत्वारिंशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।